मम प्रियः कविः संस्कृत निबन्धः प्रस्तावना साहित्यं समाजस्य दर्पणं भवति। संस्कृत साहित्ये बहवः कवयः अवस्थिताः सन्ति येषां रचनाः आजपि अमृतरूपेण पठ्यन्ते। तेषु महाकविषु कालिदासः मम प्रियः कविः अस्ति। सः कविना शिरोमणिः तथा भारतीय संस्कृतेः गौरवः च अस्ति। कालिदासस्य जीवन कालिदासः प्राचीनकालस्य विख्यातः कविः अस्ति। तस्य जीवनवृत्तं स्पष्टं नास्ति, किन्तु तस्य काव्यानां माध्यमेन तस्य प्रतिभा स्पष्टीकृता अस्ति। सः शिवभक्तः आसीत्। तस्य कवित्वं संस्कृतसाहित्ये स्वर्णाक्षरैः लिखितम् अस्ति। कालिदासस्य काव्यं कालिदासस्य प्रमुखानि काव्यानि रघुवंशं, कुमारसम्भवं, मेघदूतं च। तस्य नाटकानि अभिज्ञानशाकुन्तलं, मालविकाग्निमित्रं, विक्रमोर्वशीयं च अतीव प्रसिद्धानि सन्ति। विशेषतः अभिज्ञानशाकुन्तलं संस्कृतनाट्यसाहित्ये अद्वितीयं स्थानं धारयति। तस्य शैली कालिदासस्य शैली सलसुन्दरमार्मिकमिश्रिता अस्ति। तस्य रचनासु प्रकृतिः, प्रेम, करुणा च सजीवायन्ते। मेघदूतस्य वर्णने सः यथा मेघं जीवितवत् इव जानाति। तस्य कवितासु संस्कृतभाषायाः सौन्दर्य तथा भावगौरवं दृष्टः स्यात्।